तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलो दैवतं देवतानां च भूतानां यो यः पिता यतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरो अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शोद्धवो भानुर्दिबीजो देवकी नन्दनषष्ठेति शक्तिः बुद्धवक्षो वनो देविति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् श्याङ्गदन्वा गदाधर इत्यस्रो रदाङ्गपाणिरक्षोभ्योति नेत्रम् त्रिशाम आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् ध्यानं क्षीरोदन्वत्प्रदेशे शिशिमलसौगते मौक्तिका माला क्लस्वासनस्तः स्फटिकमणिनिभैः मक्तिकैः मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैर्व्रजतै मुक्तपीयूषवर्षैः आनन्दीनः पुनीयात् हरिनल्यगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाविर्यचन्द्रश्चन्द्रसूर्यवचनेत्रे कर्णावासा शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तः संविश्वसुरदं गगगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृश्यं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिगुरुध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सचङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणो सहारवक्षस्थलशोभिकौस्तवं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बदश्यामम् आयताक्षम् अलङ्कृतम् चन्द्राननं चतुर्बाहं श्रीवत्साङ्कितवक्षसो रुक्मिणी सत्यभामाभ्यं सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वस्थानोर्भूतानिद्रव्यः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभो शम्भुरादित्य पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्वष्टा स्तविष्टः स्तविरो ध्रुवः अग्राह्यस्वाहितः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्य ककुद्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याळः प्रत्यय सर्वदर्शनः अजः सर्वेशरः सिद्धः सिद्धिः सर्वादरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनुः
వసుర్వసుమానా సత్యః సమాత్మా సంమితః సమః అమోఘః పుండరీకాక్షో వృషకర్మా వృషాకృతిః రుద్రో బహుశిరాబబ్బుర్విశ్వయోనిస్సుశిశ్రవాः అమృతా శాశ్వతాస్తాణుః వరారోహో మహాతపాః సర్వగస్ర విద్వానుర్విక్ష్వక్సేనో జనార్దనః వేదో వేద వేదవ్యంగో వేదాంగో వేదవిత్కవిః లోకాధ్యక్ష